శ్రీ విష్ణు అష్టోత్తర శతనామస్తోత్రం. అష్టోత్తరశతం నామ్నాం విష్ణోరతులతేజసః యస్య శ్రవణమాత్రేణ నరో నారాయణో భవేత్. విష్ణుర్జిష్ణుర్వషట్కారో దేవదేవో వృషా కపిః దామోదరో దీనబంధురాదిదేవోదితే సుతః पुण्डरीकः परानन्दः परमात्मा परात्परः परसुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरसो रावणारीरमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवः माधवो मधुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यं नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां रासयः सिद्धिमाप्नुयात्. इति श्रीविष्णोरष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्.